अथ उत्तरपीठिका। श्रीललितासहस्रनामपठनफलश्रुतिः। इत्येतन्नाम साहस्रम् कथितम् ते घटोद्भव। रहस्यानाम् रहस्यम् च ललिता प्रीतिदायकम्। अनेन सदृशम् स्तोत्रम् न भूतम् न भविष्यति। सर्वरोगप्रशमनम् सर्वसम्पत्प्रवर्धनम् सर्वापमृत्युशमनम् कालमृत्युनिवारणम् सर्वज्वरार्तिशमनम् दीर्घायुष्यप्रदायकम् पुत्रप्रदम् अपुत्राणाम् पुरुषार्थप्रदायकम्। इदम् विशेषात् श्रीदेव्या स्तोत्रम् प्रीतिविधायकम्। जपेन्नित्यम् प्रयत्नेन ललितोपास्ति तत्परः। प्रातः स्नात्वा विधानेन सन्ध्याकर्म समाप्य।